गणेशाय नमः। ॐ अस्य श्रीरुद्राध्याय महामन्त्रस्य अगौरऋषि अमृतास्तुपच्छन्दः सङ्गदर्शनमूर्तिस्वरूपो योषावादित्य स एव रुद्रो देवता। ॐ नमस्ते रुद्र इति बीजम्, ॐ नमः शिवाय इति शक्तिः, शिवतराय इति कीलकम्। श्रीरुद्राध्याय महामन्त्र जपे विन्योग अतः ऋष्यादिन्यास। ॐ अगौरऋषये नमः शिरसि, ॐ अमृतानुष्टुप्छन्दसे नमः मुखे, ॐ शङ्करशनमूर्तिस्वरूपो योषावादित्य स एष रुद्रो देवतायै नमः हृदये। ॐ नमस्ते रुद्र इति बीजाय नमः गुह्ये, ॐ नमः शिवाय इति शक्तये नमः पादयोः, ॐ शिवतराय इति कीलकाय नमः इत्यस्रम्। ॐ श्रीरुद्राध्याय जपे विनियोगाय नमः सर्वाङ्गे अथ करोन्यास। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः, ॐ दर्शपूर्णमाशात्मने तर्जनीभ्यां नमः, ॐ चातुर्माशात्मने मध्यमाभ्यां नमः, ॐ ज्योतिष्ठात्मने अनामिकाभ्यां नमः, ॐ निरूढे पशुबन्धनात्मने कनिष्ठकाभ्यां नमः, ॐ सर्वकर्तात्मने करतलकरपृष्ठाभ्यां नमः, अथ हृदयादिन्यासः। ॐ अग्निहोत्रात्मने हृदयाय नमः, ॐ दर्शपूर्णमाशात्मने शिरसे स्वाहा, ॐ चातुर्माशात्मने शिखायै वर्षत, ॐ ज्योतिष्ठात्मने कवचायहम्, ॐ निरूढे पशुबन्धनात्मने नेत्रत्रयाय वौषट, ॐ सर्वकर्तात्मने अस्त्राय फट, अथ ध्यानम्। ॐ महापाऊतालनभस्थलम् त्रिभुवनम् ब्रह्माण्डमौलेश्वरान् ज्योतिष्वादिकलिङ्गमौलिविलसान् पूर्णेन्दुरागामृतैः अश्रौकामृतमेषमेव मनिषम् रुद्रानुवाकान् पठन् ध्याये दीप्तिशुद्धये धृतपदम् विप्रो विशुञ्चे शिवम्। ॐ ब्रह्माण्डम् व्याप्तदेहायमभसितुर्चरा पाशपानाभुजङ्गै कण्ठे कालाकबर्दा किरीडिच रुचिरा छन्दको दण्डहस्ताम् अक्षा रुद्राक्षमाला प्रकटितविभया शम्भवामूर्तिभेदा रुद्राक्षम् रुद्रसूक्तम् प्रकटितविभवान्न प्रयच्छन्तु सौख्यम्। ॐ प्रालेयामलबिन्दुकुन्दधवलम् गोक्षीरथेन प्रभम् भस्माभ्यम् गमनम् गदेहदमनम् ज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिभरैः प्रव्यर्चितम् योगिभिर्वन्देऽहम् शकलम् कलम् करहितम् स्थाणोर्मुखम् पश्चिमम् पश्चिममुखध्यानम्। ॐ गौरम् कुङ्कुमपिञ्जरम् शुतिलकम् व्यापाण्डुगल्लस्थलम् भ्रुविक्षेपकटाक्षवीक्षलसत् संसिक्तवर्णोत्फलम् स्निग्धम् बिम्बफलीधरम् प्रशितम्
नीलालगालं कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं रहस्योत्तरम् उत्तरमुखध्यानम् ॐ कालाभ्रभ्रमराञ्जनाचलनिभं व्यावृत्तिपिङ्गे क्षण मर्धेतुं द्वनिस्रदां सुदशनं प्रोद्भिन्नद्रविष्ट्राकुरम् सर्पप्रौढकपालशुक्तिशकलं व्याकीनसच्छेखरम् वन्दे दक्षिणमीश्वरस्य जटिलं भ्रूभङ्गरौद्रं मुखम् दक्षिणमुखध्यानम् ॐ संवर्तारुदृप्रतप्तकनकं संसिद्धतेजोरुणं गम्भीरस्मितनिस्रतोग्रदशनं प्रोद्भासिताभ्राधरम् ॐ बालेन्दौद्रतिलौलपिङ्गजटला भारप्रबद्धौरगम् वन्दे शुद्धसुरासुरैश्च निमितं पूर्वं मुखं शूलिनः पूर्वमुखध्यानम् ॐ यद्वाव्यक्तगुणोत्तरं सुवदनं षड्विंशतत्वाधिकम् तस्माद्दुर्गजवक्रमक्षयमिति ध्येयं सदा योगिभिः वन्दे तामसवर्जितेन मनसा सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं संव्यापि तेजोमयम् इत्युर्ध्ववक्त्रध्यानम् विना भस्मा त्रिपुण्डेन विना रुद्राक्षमालया पूजितोऽपि महादेवो न स्यात् तस्य फलप्रदः तस्मात् मृदापि कर्तव्यं ललाटैवै त्रिपुण्ड्रकम् ॐ हुं नमः इति रुद्राक्षान् प्रत्येकम् अभिमन्त्र्य मालां धारयेदित्युक्तं तत्रैव पूजादिकारार्थं पञ्चाक्षरजप उक्तस्तत्रैव भविष्ये महापातकयुक्तो वा मन्त्रस्यास्य जपे यथा अधिकारी भवेत् सर्वम् इति देवो ब्रवीत् शिवः सर्वसृष्टिनीलसूक्तं च पुनः षोडशमेव च एष ते द्वे नमस्ते द्वे न तं विद्वयमेव च नीदुष्टमेति चत्वारि वयं च वशुसंशया शतरुद्रीशमाख्याता युजर्वेदेन भाषिताम् वेदवेदाद्दिरामाश्च राम रामाद्वगैकता द्वौ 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 मन्त्रौ पृथक् प्रोक्तौ नमके चमके तथा इत्येव पाठ समीचीनम् ॐ विदिध्यात्मासोपचारै सम्पूज्य ॐ हरि ॐ माच्छन्दः प्रमाच्छन्दः प्रधिमाच्छन्दो अश्रीवायश्छन्दौ पङ्गलिश्छन्दौष्णिगछन्दौ बृहदीच्छन्दौ मुष्टुभ्यन्दौ विराट्छन्दौ गायत्रीच्छन्दसृष्टुभ्यन्दौ जगदीच्छन्दः प्रदिवीच्छन्दौन्दरिच्छन्दौ द्यौच्छन्दः समाश्छन्दौ नक्षत्राणिच्छन्दौ वाच्छन्दौ मनश्छन्दः स्वगच्छन्दौ हिरण्यं छन्दौ गौच्छन्दौ याश्छन्दौ सच्छन्दः प्राणायुष्माणायुष्माः व्याणायुष्माः अम्बै अम्बिकैं बालिकै नमः नयति कश्चन सर्वस्य सुभगः सुभद्रीगाङ्गाम्बीलवासिनीम् गणानन्त्वा गणवति गौं ववामहे प्रियानन्त्वा प्रियवति गौं ववामहे निधीनन्त्वा निधिपति गौं ववामहे वशौ मम आहमजानि गर्वधमा त्वमजासि गर्वधम् गायत्रे दुष्टभुजागत्या दुष्टपङ्गत्याशः ब्रयतिस्नेहागकुपसूचीः शम्यन्तु त्वा द्विपदाजाश्च दुग्बलास्त्रिपदाजाश्च खड्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचीः शम्यन्तु त्वा स
सौमा सच्छंदसाव्रत शप्रमारेखय सप्तदैव्या पूर्वेखां पन्थां मनुदृश्य धीरान्वालैर्विरैरत्यौ नरस्मिन् न्यायाग्रतौ दूरमुदैति दैवं ददुसुप्तस्य तथैवैति दूरङ्गमञ्जौति खञ्जौतिरैकन्तन्मयि मनः शिवसङ्कल्पमस्तु येन कर्मण्यपशौ मणिखिनौ यज्ञै कृण्वन्तर्दिदैकुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मयि मनः शिवसङ्कल्पमस्तु यज्ञानमुदचेतौ ध्रातुश्च दिव्यौ तिरन्तिरन्तरमृतं प्रजासु यस्मान्नरते किञ्चन कर्म क्रियते तन्मयि मनः शिवसङ्कल्पमस्तु येनैदं भूतं भुवनं भविद्यपरिग्रहीतमृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मयि मनः शिवसङ्कल्पमस्तौ यस्मिन्द्रजौ श्यामजयोद्गुगि यस्मिन् प्रतिष्ठिदारथना भाविवारा यस्मिन् चित्तगं सर्वमौतं प्रजानं तन्मयि मनः शिवसङ्कल्पमस्तौ सुहारभिरश्वानिवजन्मनुखियां मयि नीयते भिषुर्वाजिनैव यद्रविष्टं यदरिरञ्जविष्ठं तन्मयि मनः शिवसङ्कल्पमस्तु ॐ इति श्रीरुद्रव्याप्ति प्रथमोऽध्यायः।